मार्कण्डेय उवाच विशुद्ध ज्ञान देहाय त्रिवेदी दिव्य चक्षुषे श्रेयाह प्राप्ति निमित्ताय नमः सोमार्धधारिणे सर्वमेतद् विजानीयान् मन्त्राणामपि कीलकम् सोऽपि क्षेममवाप्नोति सततं जप्यतत्परः सिद्ध्यन्तु चाटनादीनि कर्माणि सकलान्यपि एतेन स्तुवतां देवीं स्तोत्रवृन्देन भक्तितः न मन्त्रो नौषधं तस्य न किञ्चिदपि विद्यते विना जप्येन सिद्ध्येत सर्वमुच्चाटनादीकं समग्राणि अपि शेत्स्यन्ति लोके शङ्कां मंहरः कृत्वा निमन्त्रयामाश सर्वमेवमिदं शुभं स्तोत्रं वैचण्डिकायास्तु तच्च गुह्यं चकारसः सप्राप्नोति सुपूर्णेन तान् यथावन्निमन्त्रिणां सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्यां मुष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति मन्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलान् विधायैनं चरणेन जपति नित्यशः स सिद्धः स गणः शोध गन्धर्वो जायते ध्रुवं न चैवापाटवन्तस्य भयं कापि न जायते नापमृत्युवशं जाति मृते च मक्षमाप्नुवात् यत्त्वा प्रारभ्य कुर्वीत जकुर्वाणो विनश्यति ततो गत्तैव सम्पूर्ण मीदं प्रारभ्यते बुधै सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जप्यमिदं सदा शनैस्त्यू जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यतै भवात्येव समग्रापि ततप्रारभ्यमिव तत् ऐश्वर्यं तत्प्रसादेन सौभाग्यारोग्यमेव च शत्रुहानि परोमक्ष स्तूयते शानकिं जनैः चणिकां हृदयेनापि यः स्मरेत् सततं नरः हृद्यं काममवाप्नोति हृदि देवी सदा वशेत् अग्रतो मुं महादेव क्रीतं कीलकबाराणं निष्किलं च तदा कृत्वा पठितव्यं समाहितैः इति कीलकस्तवः समाप्तः।